पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। अस्तु, इदानीं वयं भगवद्गीता पारायणं कुर्मः। सर्वे कृपया म्यूट् मध्ये गच्छन्तु। अस्मिन् वर्गे प्रथमवारम् इदानीं वयम् आरम्भं कुर्मः भगवद्गीता। अन्यवर्गेषु आरम्भः अभवत्, इदानीम् अत्र वयम् आरम्भं कुर्मः। अतः षोडश अध्यायः। षोडश अध्याये भगवान् श्रीकृष्णः दैवासुर संपत् विभाग योगः। दैव संपत् अथवा संपत् स्त्रीलिंगं लिखा दैवी संपत् आसुरी संपत्। संपत् इति वयं जानीमः तमिळ् भाषायां संपत् यत् उत्तमतया अर्जितं भवति तत् संपत्। संपत् आर्जनार्थमेव वयं सर्वं कार्यं कुर्मः। कार्यालये गत्वा सर्वं कष्टं सहामहे, एतत् सर्वम् अस्ति। अत्र भगवान् श्रीकृष्णः वदति, शब्दः श्रूयते, सर्वे म्यूट् मध्ये गच्छन्तु कृपया। भगवान् श्रीकृष्णः वदति, जातस्य कोऽपि अत्र जन्म प्राप्नोति तस्य सम्पद्द्वयम् आर्जनं कर्तुं शक्नोति। एकः दैवी सम्पत्, अन्यत् आसुरी सम्पत्। दैवी सम्पत् इत्युक्ते दैव सम्पत्, दैवसम्बन्धसम्पत् इति उत्तमसम्पत्। यत् वयम् अनुसरामः अथवा प्राप्नुमः तादृशसम्पत् अस्माकं हृदये भवति चेत् अस्माकं जीवनम् उत्कृष्टं भवति। वयं मोक्षं प्राप्नुमः, कृष्णस्य समीपे वयं गच्छामः। अन्य असुरसम्बन्ध एतत् सम्पत् वयम् आर्जनं कुर्मः चेत् अधोगतिः एव भवति, अस्माकं जीवनं वृथा गच्छति इति भगवान् वदति। अतः द्वयोः मध्ये कीदृशः विभागः अस्ति एतत् सर्वं अस्मिन् अध्याये भगवान् श्रीकृष्णः बोधयति। इदानीं प्रथमप्रश्नः भवति, दैवी सम्पत् का, आसुरी सम्पत् का? यदा प्रथमं ज्ञानं भवति तदा एव तोलनं कर्तुं शक्नुमः। अहं कस्मिन् सम्पत् मध्ये स्तरे अस्मि, मम चित्ते एतत् सत्त्वभावः अस्ति वा, दैवभावः अस्ति वा, अथवा असुरभावः अस्ति वा इति वयं ज्ञातुं शक्नुमः। पुनः एकैकस्य मनुष्ये द्वयमपि अस्ति। वयं दानं कुर्मः, अन्येषां कृते दयाभावं प्रकटयामः, परोपकारं कुर्मः, एतत् सर्वं भवति। अतः अस्माभिः ज्ञातव्यमेव दैवसम्पत्, दैवी सम्पत्। सम्पत् स्त्रीलिङ्गमिति कारणात् दैवी अथवा देवसम्बन्धः दैवी इति भवति, दैवः इति भवति, दैवी भवति। अनन्तरम् असुरसम्बन्धः आसुरी भवति, आसुरः भवति। सम्पत् स्त्रीलिङ्गम् आसुरी सम्पत्। अतः यदा मनुष्यः अत्र जीवति एकैकस्य हृदये द्वयमपि भवति। दयालुः भवति, सर्वं परोपकारं करोति, भजनं करोति, यागं करोति, पूजां करोति, सर्वं करोति। किन्तु अन्यरीत्या सः एव असत्यं वदति, व्यापारनिमित्तं कपटं करोति, पुनः व्यापारनिमित्तम् अथवा जीवननिमित्तं
कोपं प्रकटयति, द्रुह्यति, कुप्यति, ईदृश नेगेटिव् भावः अपि सः एव प्रदर्शयति। एकः कदाचित् आगच्छति एव, अनन्तरं वाचा ताडयति, हस्तेन न ताडयति किन्तु वाचा ताडयति, अन्यान् दुःखं कारयति अन्येषां कृते, सर्वं भवति एव। अतः अस्माकं मध्ये द्वयमपि अस्ति। यदि दैवभावः उपरि गच्छेत्, असुरभावः अधः गच्छेत् चेत् सज्जनः भवति। असुरभावः अधिकं भवति, दैवभावः न्यूनं भवति चेत् मूर्खः भवति। अतः अस्माकं लक्ष्यं किं, जीवनस्य लक्ष्यं किं? मोक्षप्राप्तिः। मोक्षप्राप्तिः। तन्निमित्तं कः मार्गः उचितः, कस्य अर्जनम् आवश्यकम्, अनुसरणम् आवश्यकं, केन कारणेन अस्माकं जीवनं फलितं जातम् इति वयं वक्तुं शक्नुमः। वृथा अस्माकं जीवनं न गतम् इति वयं कथम् अवगच्छामः? अतः अत्र भगवान् श्रीकृष्णः बोधयति। प्रथमश्लोक, द्वितीयश्लोक, तृतीयश्लोक, श्लोकत्रयं मध्ये दैवी सम्पत् विषये वदति। अस्माकं आचरणे किं किं भवति चेत् अत्र अस्माकं सम्पत् दैवी सम्पत्। अनन्तरं सः वदति आसुरी सम्पत्। अतः श्लोकत्रयमध्ये अत्र भगवान् श्रीकृष्णः एक आवलिं ददाति, अस्य विषये दैवी सम्पत् विषये वदति। अस्तु, इदानीं वयं पारायणं कुर्मः। भवन्तः सर्वे म्यूट् मध्ये एव गच्छन्तु। ओम ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपः आर्जवम्। पुनः अहम् एकवारं वदामि। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। अतः सन्धिकारणात् भिन्नरीत्या भवितुम् अर्हति। सन्धि विच्छेदं कुर्मः चेत् ईदृशं किञ्चित् भवति। पूर्णतया विच्छेदं न कृतं। यत्र पादः प्रथमपादतः द्वितीयपाद तत्र विच्छेदं कृतवान्, तेन कारणेन तदा एव वक्तुं सुलभं भवति उच्चारणार्थं। तावदेव। अभयं प्रथमम् आवलिं ददाति। दैवी भावस्य विषये किं किम् अस्माकं हृदये अस्ति अथवा अस्माकम् आचरणे अस्ति इति वयं ज्ञातुं शक्नुमः। दैवी भावः अस्ति वा आसुरी भावः अस्ति वा इति। अतः प्रथमं वदति अभयम्। अभयम् इत्युक्ते भयरहितम्। अस्माकं मनसि भीतिः न भवतु, धैर्यम् आवश्यकम्। अभयं भयरहितः। इत्युक्ते नञ्ज, अधर्मः धर्मः अधर्मः तादृशं भयम् अभयम्। अनन्तरं सत्त्व संशुद्धिः। शुद्धं शुद्धिः संशुद्धिः। सत्त्व इत्युक्ते अन्तःकरणविषये स्वस्य संशुद्धिः। बहिः किमपि कपटनाटकं करोमि, अहं सज्जनः एव, किन्तु मम अन्तःकरणं जानाति अहं दुष्टः इति। अतः अन्तःकरणे शुद्धिः। बहिः कपटनाटकेन अन्ये जनाः चिन्तयन्ति एषः दयालुः उत्तमः, तादृश अत्र कोऽपि नास्ति इति, किन्तु वास्तविकरीत्या तस्य अन्यमुखं भवितुम् अर्हति। सर्वेषां भवति इति अहं न वदामि, अन्यमुखं भवितुम् अर्हति। अत्र भगवान् श्रीकृष्णः वदति अन्येषां दृष्ट्या भवान् सज्जनः वा भिन्नविषयः, भवान् स्वस्य अन्तःकरणं शुद्धं भवतु। अन्तःकरणे शुद्धिः, सत्त्वशुद्धिः, संशुद्धिः, दृढीकरणं, केवलं शुद्धिः न, उत्तमतया शुद्धिः भवतु। ज्ञानशुद्धिः, ज्ञानयोगव्यवस्थितिः। ज्ञानं
योग ज्ञानयोग इति ज्ञानमिति ज्ञानम् आत्मज्ञानम्। अत्र भगवान् यदा श्रीकृष्णः वदति आत्मज्ञानविषये वदति। आत्मज्ञानं तस्मिन् योगः तद् किम् इति ज्ञातुं तद् तादृशम् अनुसरणं ये सर्वं ज्ञानयोगे भवति। केवलं ज्ञानार्थम् अत्र मनसि तिष्ठति किन्तु मम आचरणे भिन्नः भवति चेत् ज्ञानयोगः नास्ति। ज्ञानमस्ति तावदेव, किन्तु आचरणं न भवति चेत् किं प्रयोजनम्? अतः ज्ञानयोग ज्ञानप्राप्तिः तदनुसृत्य व्यवहारः ज्ञानयोगः। पुनः तत्र व्यवस्थितिः व्यवस्थितिः इत्युक्ते तत्र दृढविश्वासः, दृढ आचरणम्, आङ्ग्लभाषायां वदति किल स्टेड्फास्ट्नेस्, दृढसङ्कल्पः, ये सर्वम् अस्ति। किन्तु दैवीभाव आचरणे, दैवभाव आचरणे अस्माकम् एकः दृढसङ्कल्पः एतत् सर्वम्। अनन्तरं दानं, दानं तु करणीयमेव। सर्वं स्वार्थं स्वार्थम् इति भवति चेत् ईश्वरस्य समीपे गच्छति वा? कदापि न गच्छति। दमः, दमः इत्युक्ते अस्माकम् इन्द्रियाणि सन्ति, ज्ञानेन्द्रियाणि, नेत्रद्वयं, कर्णद्वयं, अनन्तरं नासिका, अनन्तरं जिह्वा, त्वक्, चर्म, सर्वं ज्ञानेन्द्रियाणि। एकैकम् एकैक सुखम् इच्छति। त्वक् किम् इच्छति? एसि आवश्यकं सर्वदा इति इच्छति। जिह्वा किम् इच्छति? लड्डुकं, सर्वदा लड्डुकं, पायसं, किमपि किमपि भवतु इच्छति। अन्य नेत्रद्वयं यत् यत् न द्रष्टव्यं तत् सर्वं द्रष्टुम् इच्छति। कर्णद्वयमपि सर्वं चलति एव, स्वस्य इच्छया श्रोतुम् इच्छति। यत् सर्वम् अधर्मविषयः अस्ति तद् विषये श्रोतुम् इच्छति, यत् अधर्मचित्रमस्ति तद् द्रष्टुम् इच्छति। सर्वं सर्वदा सेण्ट् इच्छति नासिका। अतः तादृशं वयं व्यवहरामः चेत् वयं कुत्र गच्छामः? अधोगतिः एव भवति। अतः दमः, निग्रहः, इन्द्रियाणां निग्रहः, यज्ञः। यज्ञं वयं सर्वे जानीमः। यज्ञः, अनन्तरं यागः, अनन्तरं पूजा, एतत् सर्वं यज्ञः, यज्ञशीलः भवतु। स्वाध्यायः, स्वाध्यायः कुत्र, कस्मिन् विषये स्वाध्यायः? अत्र वेदानां विषये, शास्त्राणां विषये स्वाध्यायः। इदानीं स्वाध्यायः आवश्यकः इति भगवान् श्रीकृष्णः वदति। वेदज्ञानं, शास्त्रज्ञानम् आवश्यकं। किन्तु अहम् एकं योजयामि, भगवान् श्रीकृष्णस्य मनसि किम् अस्ति इति अहं योजयामि। भगवान् श्रीकृष्णः वदति वेदं जानातु, वेदं पठतु, शास्त्रं पठतु इति। शास्त्रं कया भाषया लिखितमस्ति? संस्कृतेन। अतः यदा भगवान् श्रीकृष्णः शास्त्रं पठतु इति वदति चेत्, अध्याय स्वाध्यायं करोति वदति चेत् आरम्भ टूल् संस्कृतम्। अतः संस्कृतज्ञानं विना कथं वयं शास्त्रं पठित्वा यथावत् वयम् अर्थम् अवगन्तुं शक्नुमः? अन्य आङ्ग्लभाषया अनुवादः भवति चेत् कियत् दोषः भवति? तेषां चिन्तनानुसारम् अनुवादं कुर्वन्ति। ते वास्तविकम् अस्माकं ऋषिजनैः यत् उक्तं तादृशं न कुर्वन्ति। स्वस्य चिन्तनम् अत्र आनयति, विपरीतमपि कदाचित् आनयति। अतः संस्कृतज्ञानम् आवश्यकं। भगवान् श्रीकृष्णः साक्षात् न उक्तवान्, किन्तु अर्थः वयम् अवगन्तुं शक्नुमः। अतः वयं सर्वे संस्कृतं पठामः, केन कारणेन? भगवान् श्रीकृष्णः इच्छति। अनन्तरं तपः, तपः अपि कठोर आचरणं, एतत् सर्वं निग्रहम्, एतत् सर्वं तपः, दृढविश्वासः, दृढसङ्कल्पः, एतत् सर्वं तपमध्ये भवति। तपः, आर्जवम्, आर्जवं ऋजुत्वमेव आर्जवम्। ऋजुत्वम् इत्युक्ते पुनः आर्जवमपि अहं न जानामि, ऋजुत्वमपि अहं न जानामि। भवान् आर्जवस्य अर्थं ऋजुत्वं, ऋजुत्वस्य अर्थम् आर्जवम् वदति चेत् अहं किं करोमि? वदामि वदामि। आर्जवं कः अर्थः इत्युक्ते,
यत् सम्यक् इति चिन्तयति धर्मरीत्या तत् भवान् स्वयम् आचरति, तत् भवान् स्वयं वदति, आचरणे दर्शयति। अनन्तरम् अन्यजनैः सह अपि यदा व्यवहारः भवति तादृशं भवतु, कपटं न भवतु। तानपि कपटरीत्या स्वार्थनिमित्तं दुर्मार्गे न प्रेषयतु। ईदृशं नास्ति चेत् आङ्ग्लभाषायां वदति स्ट्रैट् फार्वर्ड् जनः, तादृशं भवितव्यम्, आर्जवं, तदेव अर्थः। इति एकैक आवली समाप्तः न भवति, द्वितीयश्लोके अपि न समाप्तः, तृतीयश्लोके एव समाप्तः भवति। यदा वयम् अग्रिमवर्गे वयं द्वितीयश्लोकं पठामः। इदानीं वयं कुत्र स्मः? अत्र सप्तमोऽध्याये अद्य वयं सङ्ग्राह्यविषयाणां विषये पठामः। अत्र आरम्भे लिखितमस्ति पुटसङ्ख्या 13, पाठः सप्तमः पाठः। सङ्ग्राह्यविषयाः तत्र सूर्यः इति लिखितमस्ति। सूर्यः तत्र नारायणस्तुतिः एषः, एषः स्तुतिः नारायणस्तुतिः। तत्र सूर्यमण्डलम् इति लिखितमिति कारणात् तत्र शीर्षकं सूर्यः इति दत्तमस्ति। वास्तविकरीत्या नारायणस्तुतिः। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मय वपु धृत शङ्खचक्रः। कोऽपि अत्र गीतं जानाति चेत् स्वररीत्या सर्वं वक्तुं शक्नोति। मम सामर्थ्यं नास्ति, अतः अहम् अन्यत्र ये सर्वं मिलति स्यात् शृणुमः। अत्र अस्माकं श्लोकस्य अर्थावगमनम् अत्र पर्याप्तं। श्लोके किम् उक्तम् इति वयं जानीमः। सामान्यविषयः, स्तुतिः एव, स्तोत्रं, गभीर अर्थम् इति तत्र किमपि नास्ति। ध्येयः चेत् ध्यानं करोतु, ध्येयः ध्यानं कर्तुं योग्यः इति अर्थः। ध्येयः सदा, अद्य श्वः परश्वः इति सदा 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 सवितृमण्डलमध्यवर्ती। सवितृमण्डल इत्युक्ते सूर्यमण्डल, सविता इत्युक्ते सूर्यः, सवितृ प्रातिपदिकं मूलशब्दः सविता। सविता इत्युक्ते सूर्यः, मण्डलं वयं जानीमः सूर्यमण्डले, सूर्यमण्डलमध्यवर्ती, मध्ये तिष्ठति। कः तिष्ठति? नारायणः। अत्र अग्रिम पङ्क्त्याम् अस्ति नारायणः। नारायणः कुत्र तिष्ठति? सवितृमण्डल सन्निविष्टः, उपविष्टः, उपविशति। कुत्र उपविशति? तस्य आसनं किं? तस्य आसनं कमलं, कमलासने उपविशति। अतः सरसिज आसनं, सरसि जायते इति सरसिजा। पद्मं कुत्र तस्य उत्पन्नः भवति? सरसि इत्युक्ते जलाशयः, तडागः। अतः तडागे कमलम् उत्पन्नं भवति। तत् कमलं नारायणस्य आसनम्। तदेव अत्र उक्तमस्ति। नारायणः सरसिजा, सरसिजा इत्युक्ते अत्र पुष्पमेव, अत्र कमलपुष्पं। यद्यपि सरसि जनयति सर्वं कमलपुष्पं भवतु अथवा लिल्ली पुष्पं भवतु, एतत् तस्य कमलपुष्पमेव। सरसिज आसनम्, आसनं जानीमः। सन्निविष्टः, सम्यक् अत्र उपविष्टवान् अस्ति। केयूरवान् मकरकुण्डलवान्, सर्वम् आभरणानि, केयूराभरणम् अत्र धरति। वयं वेङ्कटेशं पश्यामः चेत् ईश्वरं अलङ्कारं भवति, अत्र भवति सर्वं केयूरम्। अनन्तरं मकरकुण्डलं, मकर वयं जानीमः जन्तुः मकरं, तादृशं भवति मकरकुण्डलं, मकरकुण्डलवान्।
ज्ञानम् इत्युक्ते ज्ञानं वयं जानीमः तत्र पाण्डित्यम् अथवा यत् भवति चेत् तत् अस्माकं जीवनस्य उद्धरणाय भवति तादृशं ज्ञानं केवलं ज्ञानम् अस्ति पर्याप्तं वा अत्र उपरि ट्याङ्क् मध्ये यथा अहम् अन्यवर्गे उक्तवान् जलमस्ति पर्याप्तं वा तत्र पाकप्रकोष्ठे यदा उद्घाटयामः चेत् जलम् आगन्तव्यं किल वयं जानीमः विद्युत् शक्ति वयं जानीमः एलेक्ट्रिक् पवर् जानीमः अस्तु ज्ञानमस्ति शक्तिः अस्ति तस्य उपयोगः कथं करणीयम् अस्माकं गृहे विद्युत् दीपः कथं ज्वलन्ति अनन्तरम् अस्माकं सङ्गणकं विद्युत्कारेण कथं कार्यं करोति व्यजनं कथं भ्रमति अनन्तरं दूरदर्शनं कथं वयं पश्यामः तत्र योजनं केवलं विद्युत् अस्ति इति कारणात् तत्र कार्यं करोति वा दूरवाणी कार्यं करोति वा अथवा सङ्गणकं कार्यं करोति वा अथवा दीपः ज्वलति वा शक्तिः अस्ति एका तस्य प्रयोगः कार्यार्थं तदेव विज्ञानं ज्ञानं विज्ञानम् अत्र वयं जानीमः सूर्यशक्तिः अस्ति सूर्यशक्तितः वयं विद्युत्शक्तिः प्राप्तुं शक्नुमः इति चिन्तनम् अस्ति किन्तु कथं करणीयं ज्ञानम् अस्ति किन्तु तन्निमित्तं यत् कार्याणि करणीयानि तत्सर्वं विज्ञानगणे गच्छति तादृशमेव जलम् उपरि तत् पोटेन्शियल् एनर्जी अस्ति तद् वयं विद्युत्शक्ति मध्ये परिवर्तनं कर्तुं शक्नुमः ज्ञानम् अस्ति किन्तु कथं कुर्मः तन्निमित्तं कः उपायः अतः कीदृश टर्बैन् अनन्तरं हाइड्रो एलेक्ट्रिक् प्राजेक्ट् सर्वं तदेव जलशक्तिः अत्र पुनः उपरि अस्ति इति कारणात् अतः स नाळद्वारा आगच्छति अनन्तरं तेन कारणेन एक टर्बैन् कार्यं करोति अनन्तरं तेन कारणेन अत्र विद्युत् शक्तिः भवति परिवर्तनं भवति एतत् सर्वं विज्ञानम् अतः केवलं ज्ञानम् अस्ति मम उन्नतिनिमित्तं सर्वदा मया सत्यमेव वक्तव्यं ज्ञानम् अस्ति अनन्तरं सूर्यनमस्कारः करणीयम् इति ज्ञानम् अस्ति कथं करणीयम् इत्यपि ज्ञानमस्ति किन्तु अहं न करोमि चेत् किं प्रयोजनं करणीयं किल अतः ज्ञानम् एकः विषयः किन्तु आचरणम् अन्य अतः विज्ञान ज्ञानविज्ञान तदपि ददाति मोक्षमपि ददाति कः ददाति सूर्यः ददाति तं महापापहरं सामान्यपापः न महापापमपि हरति वयं किमपि पापं कृत्वा तन्निमित्तं पापं न करोतु अकस्मात् सन्दर्भवशात् किमपि पापः जातः चेत् इदानीं सूर्यः अस्ति सः पापं मम पापं हरति अतः अहं यावत्पर्यन्तं इच्छानुसारं पापं करोमि अन्तिमदिने अहं सूर्यं नमस्करोमि मम पापं हरतु इति सः हरति इति चिन्तनं मास्तु सः पापं हरति इति कारणात् पाप हरति इति पापहरं द्वितीयविभक्ति अनन्तरं सामान्य लघु पापं पिक् पाकेट् इति न सर्वं महापापमपि सः हरति देवः देवं तं सूर्यं अहं प्रणमाम्यहम् अहं प्रणमामि बहु स्तुतिमध्ये अधिक कष्टं न भवति सामान्यतया लघुपदानि भवन्ति पदानाम् अर्थं भवति चेत् वयम् अवगन्तुं शक्नुमः अस्तु अग्रे गच्छामः चेत् संस्कृतवाङ्मयपरिचयः काव्यं संस्कृतकाव्यविषये वदति संस्कृतकाव्यं काव्यं स्थूलतया वयं द्विविधा विभजनं कर्तुं शक्नुमः एक दृश्यकाव्यम् अन्यत् श्रव्यकाव्यं श्रव्यकाव्यम् इत्युक्ते तत्र दर्शनं नास्ति शृणुमः श्रव्यकाव्यं यत् काव्यं वयं श्रोतुं शक्नुमः तद् श्रव्यकाव्यम् उदाहरणार्थं रघुवंशम् अनन्तरं वाल्मीकिरामायणं एतत् सर्वं श्रव्यकाव्यं दृश्यकाव्यं यत् वयं पश्यामः नाटकम् अभिज्ञानशाकुन्तलं सर्वं मालविकाग्निमित्रम् इति नाटकानि तत्र श्रवणमपि भवति दर्शनमपि भवति इदानीं सर्वं टीवी सीरियल् सर्वं काव्यं न दृश्यविषयः
अनन्तरम् अत्र अस्माकम् आकाशवाणी श्रव्यविषयः आकाशवाणी श्रव्यविषयः अत्र दूरदर्शनं दृश्यविषयः अत्र काव्यम् अत्र पुनः अत्र एकः श्लोकः अस्ति अवगच्छति किल एकरीत्या अत्र दृश्यकाव्यं श्रव्यकाव्यम् इति भवति अन्ये एकविभागः अपि अस्ति तत्र केवलं संस्कृते अस्ति त्रिविधकाव्यानि एकः तु पद्यकाव्यं सर्वभाषासु पद्यकाव्यम् अस्ति पद्यरीत्या पद्यं पोयं यत्र छन्दस् भवति तद् काव्यम् इति अङ्गीकुर्वन्ति कार्तिकेय किमपि लिखति चेत् काव्यं न भवति यथा योग्यं तथा कालिदासः एव कविः लिखति चेत् ते नियमः भवति श्लोकरचना भवति किं किं भवितव्यम् इति अत्र वयं पठितुं शक्नुमः अत्र उक्ताः किं भवति चेत् तत् काव्यम् इति अङ्गीकारः भवति इति कथं काव्यलेखनं भवितव्यं तादृशं कोऽपि लिखति चेत् तत् काव्यं सर्वासु भाषासु काव्यम् अस्ति अनन्तरम् अत्र गद्यमपि काव्यं भवति पद्यं काव्यं गद्यं यथा वयं वाक्यं वदामः तादृशं गद्यं प्रोसाद तदपि काव्यम् इति गणना मध्ये अत्र भवति केवलं संस्कृते अन्यत्र गद्यकाव्यं नास्ति मम चिन्तने अस्ति चेत् वदतु अहमपि जानामि सर्वभाषासु सामान्यतया पोयं काव्यम् इति अङ्गीकुर्वन्ति किन्तु यत् वाक्यस्तरे भवति तद् काव्यम् इति अङ्गीकारः नास्ति अत्र संस्कृते अस्ति समस्तभूरित एतत् सर्वं बहु उत्तमतया लिखितं चेत् तदपि काव्यं गद्यकाव्यं तृतीयकाव्यमस्ति चम्पूकाव्यं तत्र पद्यमपि भवति गद्यमपि भवति द्वयोः यत्र मिश्रणं भवति तत्र चम्पू इति वदामः चम्पूकाव्यं मिश्रकाव्यं तत्र पद्यमपि भवति गद्यमपि भवति पुरातन सिनेमा वयं पश्यामः सर्वं चम्पू एव घण्टात्रयं चित्रं चलति चलच्चित्रं बहुवर्षेभ्यः पूर्वं तत्र अर्धभागं किमपि वदति अन्य अर्धभागं एकं गीतम् अनन्तरं एकगीतम् अनन्तरं किञ्चित् वचनम् अनन्तरं गीतं वचनं गीतं वचनं गीतं वचनं गीतं वचनम् इति एव अन्तिमपर्यन्तम् आसीत् इदानीमपि अत्र सिनेमा मध्ये पश्यामः चेत् सर्व गीतानि निष्कास्य केवलम् एकं चलच्चित्रं निर्मातुं सामान्यजनाः भीतिम् अनुभवन्ति न कुर्वन्ति अत्र तमिळ् भवतु हिन्दी भवतु हिन्दी सिनेमा भवति चेत् तत्र किञ्चित् वचनं भवति अनन्तरम् एतत् गीतं भवति अनन्तरं युद्धं भवति सर्वं भवति याक्षन् भवति सर्वं भवति मिश्रणं सर्वम् अतः यत्र पद्यं गद्यं द्वयोः प्रयोगः भवति तस्य नाम काव्ये तस्य नाम चम्पू चम्पू अत्र पुस्तके अस्ति अतः काव्यस्य विभजनं गद्यं पद्यं चम्पू इति अपि वयं कर्तुं शक्नुमः अन्यरीत्या विभजनं कुर्मः चेत् दृश्यकाव्यं श्रव्यकाव्यम् इति अपि वयं कर्तुं शक्नुमः अस्तु अत्र पुनः एकः श्लोकः अस्ति नाटकं सप्रकरणं भासः प्रहसनं डिमः व्यायोग समवाकारौ व्यायोगः समवाकारः वीति अंक इगामृगा दश ये सर्वं किञ्चित् सन्धि विच्छेदं कुर्मः चेत् दश दश नाटकानां रूपकम् इति वदामः रूपकस्य एतद् विषये वदति दशविध नाटकानि भवन्ति नाटकं रूपकं मध्ये नाटकम् इति एकः नाटकम् अनन्तरं सप्रकरणम् अनन्तरं भासः प्रहसनं डिमः व्यायोगः समवाकारः वीतिः अंकः इहामृगा इति दश
वयमपि जानीमः। इदानीं पश्यतु नाटकम् अत्र 10 न संस्कृते 10 अन्ये तमिळ् मध्ये वयं पश्यामः चेत् पूर्वतनकाले मनोहरः अनन्तरं षण्मुखम् एते नाटकं कृतवन्तः। कथम् इत्युक्ते स्वर्गलोकम् अत्र आनयति स्टेज् मध्ये। मनोहर महोदयस्य नाटकं भवन्तः दृष्टवन्तः वा न जानामि। अहं षण्मुखस्य नाटकमपि दृष्टवान्। तस्मिन् काले नाटकम् इत्युक्ते बहु वेषभूषण अनन्तरं स्टेज् सेट्टिङ्ग् कति एकदिनं पूर्णतया स्टेज् सेट्टिङ्ग् कुर्वन्ति। इन्द्रलोकम् आनयति, सर्वं करोति। जल समुद्रम् आनयति तत्र ईदृश तदपि एकं नाटकम्। अनन्तरं किं जातम् अत्र एस्.वी. शेखर् नाटकम्, अनन्तरं क्रेसी मोहन् नाटकं, तदपि नाटकमेव। किमपि तादृशवेषभूषणं नास्ति, सः कार्यानतः आगच्छति, साक्षात् तत्र स्टेज् मध्ये गच्छति, नटति, गच्छति। तदपि एकं नाटकं, द्वयोः भेदः अस्ति। अनन्तरम् अन्य एकं नाटकमपि अस्ति, सामान्यतया ग्रामेषु भवति, तेरुकूत्तु इति वदामः। पुरतः किमपि करोति एकरीत्या तत् नाटकं, तदपि तेरुकूत्तु एकं नाटकम्। अतः तादृशं भिन्नभिन्नरीत्या नाटकानि भवन्ति। अत्र केरळमध्ये अन्यरीत्या एकं नाटकं भवति। अत्र संस्कृते 10 नाटकानि आसन्। तस्य अत्र आवलिः दत्तः, तद् अस्माकं कृते बहु सर्वं कण्ठस्थीकरणीयम् इति न, तादृश 10 नाटकानि अस्माकं संस्कृतवाङ्मये अस्ति इति ज्ञानं भवति चेत् पर्याप्तं। तदेव रूपकं, नाटकम् इति वदामः, रूपकमेव नाटकं। रूपं द्रष्टुं शक्नुमः इति कारणात् रूपकं, नटति इति कारणात् नाटकम्। अस्तु, तत्र प्रधाननाटकम् अभिज्ञानशाकुन्तलं, कालिदासस्य अभिज्ञानशाकुन्तलम्। अनन्तरं भवभूतेः उत्तररामचरितं, सर्वं नाटकानि। अनन्तरं स्वप्नवासवदत्तं वासस्य, अनन्तरं वेणीसंहारं भट्टनारायणस्य, मृच्छकटिकं शूद्रकस्य, प्रसिद्धनाटकानि। केचन जनाः इदानीमपि वदन्ति संस्कृतं कदापि भाषमाणा भाषा न आसीत्, वेदभाषा आसीत्, स्तुतिः अनन्तरं शास्त्राणि एतत् सर्वम् आसीत्, किन्तु जनाः भाषणं कदापि न कृतवन्तः इति केचन जनाः इदानीं वदन्ति। तेषां कृते एतत् दर्शनीयं। यदा न भाषणं करोति चेत् तत्र काव्यं भवितुम् अर्हति, अहम् अङ्गीकरोमि। अधिकजनाः अत्र संस्कृतेन भाषणं न कुर्वन्ति, किन्तु रघुवंशं काव्यं पठन्ति, रामायणं पठन्ति, भागवतं पठन्ति, योग्यविषयः। अत्र काव्यम् अस्ति इति कारणात् अत्र जनाः भाषणं कुर्वन्ति इति प्रमाणं न भवति। किन्तु नाटकं भवति चेत् अत्र द्रष्टारः के? इदानीं संस्कृतनाटकम् अत्र करोमि चेत् के द्रष्टुम् आगच्छन्ति? ये संस्कृतं जानन्ति ते एव आगच्छन्ति किल, अन्ये जनाः आगच्छन्ति वा? नाटकम् अभिज्ञानशाकुन्तलं यत्र नाटकं करोति चेत् कालिदासः रचितवान्, अन्ये जनाः अत्र मञ्चे एतत् दर्शयति चेत् द्रष्टारः के? द्रष्टारः ये संस्कृतं जानन्ति एव द्रष्टारः भवितुम् अर्हति किल। कथं ते जानन्ति? यदा भाषणे भवति चेत् अत्र भाषणमेव भवति किल नाटके। यत्र भाषणं न भवति तत्र नाटकं कदापि कर्तुं न शक्नुमः। जनाः न गच्छन्ति, केन कारणेन तेषां मुखे संस्कृतं नास्ति, ते संस्कृतवाक्यानि न अवगच्छन्ति। तदा कथा किमर्थम् अत्र 1 घण्टा उपविशन्ति? अतः यत्र नाटकमस्ति तत्र भाषणम् अस्ति इति एव अवगमनं भवितव्यम्। इदानीं भाषणं मध्ये न्यूनं जातम् अङ्गीकरोमि, किन्तु कदापि संस्कृतेन येन केनापि भाषणं न कृतम्। इदानीं ये जनाः आधुनिकजनाः किमपि किमपि कल्पयित्वा भाषणम् आनयन्ति इति कोऽपि वदति चेत् अत्र प्रमाणमस्ति। कालिदासस्य अभिज्ञानशाकुन्तलम्, अनन्तरं तस्य अन्य एकं नाटकमपि अस्ति, मालविकाग्निमित्रं। बहु नाटकानि सन्ति। कथं केवलम् एकनाटकमिति न, बहु नाटकानि। तस्मिन् काले सिनेमा नासीत्, नाटकानि एव। अनन्तरं जनाः सर्वे संस्कृतेनैव भाषणं कृतवन्तः इति कारणात् संस्कृतनाटकानि एव आसन् बहुवर्षेभ्यः पूर्वम्। अस्तु, अनन्तरम् अत्र काव्यानि, 5 महाकाव्यानि, सामान्यकाव्यं न, महाकाव्यं। तत् कालिदासस्य 2 अस्ति। अत्र रघुवंशम्, अनन्तरं कुमारसम्भवम्, अनन्तरं भारवेः किरातार्जुनीयम्,
महाभारतकथा किरातार्जुनीयम् अनन्तरं मागः तस्य शिशुपालवधं कृष्णकथा शिशुपालवधम् एवं नैषधीयचरितं नैषधीयचरितमध्ये नळ दमयन्ती कथा श्रीहर्षः सर्वं अतः पञ्च महाकाव्यानि सन्ति संस्कृतवाङ्मये अनन्तरं प्रसिद्धानि गद्यकाव्यानि अहम् उक्तवान् किल गद्यमपि अत्र काव्यरीत्या अत्र संस्कृते गणना भवति इति अतः कादम्बरी बाणस्य कादम्बरी बहु प्रसिद्ध एक गद्यकाव्यम् अनन्तरं सुबन्धोः वासवदत्ता सुबन्धुः लेखकस्य नाम सुबन्धोः वासवदत्ता अनन्तरं दण्डी बहु प्रसिद्धः दण्डिनः दशकुमारचरितम् इति एक गद्यकाव्यं प्रसिद्धगद्यकाव्यानि अन्ये गद्यकाव्यानि सन्ति किन्तु प्रसिद्धानि न सन्ति प्रसिद्धानि गद्यकाव्यानि अनन्तरं प्रसिद्धानि चम्पूकाव्यानि चम्पू अहं पूर्वमेव उक्तवान् मिश्रणमेव चम्पूकाव्यानि अत्र चम्पू अस्ति एषः अस्ति किल भोजदेवः भोजराजा सः भोजदेवः सः राजा अपि आसीत् अनन्तरं सः ऋषिः अपि आसीत् सः संस्कृतपण्डितः अपि आसीत् कालिदासस्य मित्रं भोजदेवः चम्पूरामायणं लिखितवान् अद्यपर्यन्तं चम्पूरामायणपुस्तकं मिलति वयं पठितुं शक्नुमः प्रिण्टिङ्ग् मध्ये अस्ति चम्पूरामायणम् अनन्तरं चम्पूभारतम् अनन्तरं नीलकण्ठदीक्षित विजयचम्पूः तदपि मिलति उत्तमं काव्यं सर्वं चम्पूकाव्यं नीलकण्ठदीक्षितः नीलकण्ठविजयचम्पूः चम्पूकाव्यानि अपि सन्ति अनन्तरम् अत्र वयम् आगच्छामः चेत् कथा सामान्यकथा अहं कथां पठामि पूर्वं सगरः नाम नृपः आसीत् तस्य पत्नीद्वयम् आसीत् किन्तु एकः अपि पुत्रः न आसीत् अतः सगरः दुःखितः अभवत् अनन्तरं सः एकं मुनिवरं सेवितवान् पुत्रभाग्यं न भवति चेत् किं करोति एकं मुनिवर समीपे गच्छति प्रार्थनां करोति मुनिवर्गः सन्तुष्टः अभवत् सः वरम् अयच्छत् सर्वं लङ् मध्ये अस्ति सः वरं दत्तवान् सः मुनिः वरं दत्तवान् सगरस्य ज्येष्ठा पत्नी विभजनं कुर्मः चेत् ज्येष्ठा पत्नी अथवा समस्तपदं भवति चेत् ज्येष्ठपत्नी सगरस्य ज्येष्ठपत्नी एकं पुत्रम् अलभत प्राप्तवती एकं पुत्रं प्रसूतवती अथवा प्राप्तवती अलभत तस्य नाम असमञ्जः कनिष्ठा पत्नी अथवा कनिष्ठा पत्नी पृथक् वदामः चेत् कनिष्ठपत्नी समस्तपदं कनिष्ठपत्नी 60,000 पुत्रान् अलभत 60 पुत्रान् इति न 60,000 अस्तु पुत्रान् अलभत कालः अतीतः कालः गतः कालः अतीतः सर्वे पुत्राः अवर्धन्त अत्र सर्वम् आत्मनेपदिरूपं लङ् मध्ये अस्ति राजपुत्रः असमञ्जः बहु दुष्टः आसीत् सः विनोदार्थं नगरस्य अन्यान् बालान् जले क्षिपति स्म क्षिप्तवान्
नृपस्य श्रद्धा अहो न्याये नृपस्य श्रद्धा तावत्पर्यन्तं वयं पठितवन्तः इति चिन्तयामि पुत्रमपि असमञ्जं सः निष्कासितवान् अहो न्याये नृपस्य श्रद्धा आं महोदय आं महोदय अनन्तरम् अत्र पुस्तके प्रश्नाः सन्ति नृपस्य नाम किम् नृपस्य नाम सगरः राजकुमारः कीदृशः आसीत् बहु दुष्टः आसीत् जनाः किमर्थं दुःखिताः अभवन् किमर्थं दुःखिताः अभवन् सः राजकुमारः अनेकान् बालान् मारयति राजकुमारः अनन्तरं जनाः किमर्थं दुःखिताः सः किं कृतवान् राजकुमारः सर्वान् जले स्थापितवान् मरणं कारितवान् कः निर्णयम् अयच्छत् निर्णयं कः करोति राजा एव नृपः निर्णयं जनाः अन्ये सचिवाः आलोचनां यच्छन्ति किन्तु निर्णयः राजा एव करोति किल नृपः पुत्रं किं कृतवान् नृपः पुत्रं राज्यतः निष्कासितवान् बहिष्कृतवान् बहिष्कारः इति वयं जानीमः किल बहिष्कृतवान् अग्रिमः मध्ये गन्तुम् इदानीं समयः नास्ति इदानीं कथासमयः अद्य का कथां कथयति नमस्ते महोदय अद्य अहं कथां कथयामि भवती कथयति चेत् बहु उत्तमं नमस्ते अद्य अहम् एकं कथां कथयामि एतत् एक वृद्धा माता तस्याः कथा अद्य वयम् एकं पारायणं कृतवन्तः भगवद्गीतायां श्लोकं तस्मिन् मध्ये दृढविश्वासविषये महोदय उक्तवान् तद् स्वीकृत्य अहम् एतत् कथां कथयामि एका वृद्धा आसीत् सा क्षीरस्य व्यापारं करोति प्रतिदिनं प्रातःकाले उत्थाय सः क्षीरस्य व्यापारं करोति किन्तु प्रथमं सा एकम् आश्रमम् अस्ति तन् आश्रमं मध्ये गत्वा क्षीरं ददाति अनन्तरमेव व्यापारं करोति तस्मिन् आश्रमे एकः मुनिः अवसत् एतत् आश्रमम् एकं नदी अस्ति नद्याः अन्यतीरे अस्ति प्रतिदिनं सा वृद्धा गच्छति गत्वा क्षीरं ददाति प्रतिदिनं यदा कदा मुनिः मिलति मुनिः सर्वदा वदति किं वदति इत्युक्ते हे वृद्धे जीवने किमपि असाध्यम् इति नास्ति यदा कष्टं भवति तदा ईश्वरस्य नाम वदतु असाध्यमपि साध्यं भवति इति सर्वदा मुनिः वदति किञ्चित् कालानन्तरं किम् अभवत् इत्युक्ते वृष्टिः आगतः सर्वत्र जलं मार्गे जलं नद्याम् अपि पूर्णतया जलम् अस्ति किन्तु एतत् एता वृद्धा किमपि न चिन्तयति सा ईश्वरस्य नाम वदति नद्याम् उपरि चलति आश्रममपि प्राप्नोति क्षीरं ददाति मुनिः एतत् दृष्ट्वा बहु आश्चर्यचकितः सः वृद्धस्य समीपम् आगत्य पृच्छति हे वृद्धे मार्गे सर्वत्र जलम् अस्ति भवती कथम् आगतवती इति सः पृच्छति वृद्धा वदति भवान् उक्तवान् किल ईश्वरस्य नामं वदतु असाध्यं कार्यमपि साध्यं भवति तदेव अहं कृतवती इति मुनिः तस्याः वाक्यं श्रुत्वा बहु आश्चर्यचकितः इदानीं मुनिः चिन्तयति एषा तु महिला बहु वृद्धा अपि यदि वृद्धा जलस्य उपरि गन्तुं शक्नोति तर्हि अहं तो मुनिः निश्चयेन गन्तुं शक्नोमि इति
सः किं कृतवान्? नदीतीरं गतवान्। गत्वा पादं नद्यां स्थापितवान्। किम् अभवत् तस्मिन् समये? सः अधः एव पतितवान्। समीपे तस्य शिष्यः झटिति तां सुरक्षितवान्। दृढविश्वासः बहु आवश्यकम्। यदि दृढविश्वासः भवति तर्हि असाध्यं कार्यमपि साध्यं भवति इति एव एतत् कथा। धन्यवादः महोदय। सर्वेषां प्रेरणा भवति। केन कारणेन कथां भवन्तः कथयन्तु इति वदामि। वयं जानीमः चेदपि चिन्ता मास्तु। सर्वदा एक नूतनकथा एव आवश्यकम् इति अपि नास्ति। यां कथाम् अहम् उक्तवान् तां कथामपि भवन्तः वदन्तु। कारणं यदा भवन्तः कथां कथयन्ति तदा चिन्तनम् अन्यभाषया भवितुं न अर्हति। चिन्तनमपि संस्कृतेन भवति चेदपि संस्कृतेन कथाकथनं भवति। अतः यदा कथनं कुर्मः तदा अस्माकं चित्तं कथायां फोकस् भवति। तस्मिन् समये संस्कृतेन चिन्तनं भवति। कालक्रमे ईदृशमेव अभ्यासः दातव्यः। यथा अस्माकं बुद्धिः अस्ति किल, तस्यपि अभ्यासः आवश्यकः। अभ्यासं विना किमपि न जानाति कथं करणीयम् इति। सर्वम् अस्माकं बुद्धिः अपि कम्प्यूटर् एव अस्ति किल, तस्य किञ्चित् फीड् आवश्यकम्, अभ्यासः आवश्यकः। अतः ईदृशं कथं संस्कृतेन चिन्तनं करणीयं तस्यपि अभ्यासः आवश्यकः। सर्वम् अभ्यासः। केवलं गृहस्य मार्जनं करणीयं चेत् तत्रापि अभ्यासः नास्ति चेत् अवकरिका इतः तत्र गच्छति ततः अत्र आगच्छति, बहिः न गच्छति। यथा अस्माकं लघुपुत्री करोति चेत्, लघुपुत्री बहु प्रयत्नेन सर्वं करोति किन्तु धूलिः बहिः न गच्छति। धूलिः इतः तत्र गच्छति ततः अत्र आगच्छति। कारणम् अभ्यासः आवश्यकः एव। अतः वयं सर्वे किं कुर्मः, प्रयत्नं कुर्मः, लघुकथां कथयामः। ईदृश सभा कुत्रापि न मिलति। कुत्र भवान् अथवा भवती कथां वक्तुं शक्नोति? आं महोदय, एतद् बहु लाभाय भवति। एक सभा अवसरः महोदय निर्मिता अस्ति, तस्य सदुपयोगं कुर्मः। इतोपि जनवरी मासपर्यन्तम् अस्माकम् एका सभा मिलति कथां वक्तुं। तादृशं वयं चिन्तयामः चेत् अहमपि करोमि अनन्तरम् अत्र बहिस्तात् कोऽपि नास्ति। वयं सर्वे मित्राणि, एककुटुम्बजनाः एव। दोषः भवति चेत् लज्जा भवितव्यम् इति न। अभ्यासार्थम् ईदृश एक सभा आवश्यकी। अतः तस्य सदुपयोगं वयं कुर्मः। सामान्यतया एतद् प्रवेशपाठे सिलेबस् मध्ये सर्वं नास्ति। प्रतिवर्षं एतत् कर्तुमपि न शक्नुमः। केन कारणेन अत्र षड्मासः इदानीं वयम् अग्रिमं परिचयं पठामः। सामान्यस्थितिः भवति चेत् इदानीं सर्वे ये प्रवेशं पठन्ति, यदा परीक्षां लिखित्वा इदानीं परिचयपाठः चलति। किन्तु एतस्मिन् वर्षे परिचयपाठसमये इदानीं वयं प्रवेशमेव एक्स्टेण्डेड् एतद् भवति शिक्षणम्। अतः समयः अस्ति, किञ्चित् अस्माकं वर्धनं भवतु इति चिन्तनं। तादृशं वयं कुर्मः वा? आं महोदय। अन्यस्य कस्यापि किमपि सन्देहः अस्ति चेत् पृच्छतु। इतोपि अस्माकं लक्ष्यं किम्? संस्कृतेन वदामः, एक्स्टेम्पोर् रीत्या संस्कृतेन भाषणं वदामः चेत् शीघ्रं वयं सर्वे संस्कृतेन सम्भाषणं कर्तुं समर्थाः भवामः। यथा मुख्ये संस्कृतं भवति तदनन्तरम् अवगमनं, पुस्तकपठनं सर्वं सुलभम्, अतिसुलभं भवति। नो चेत् कष्टकरम् इति दृश्यते। अस्तु, एकवारं कथां कथयतु, तदनन्तरं विश्वासः भवति। तदनन्तरं पुनः द्विवारं त्रिवारं कथां कथयति चेत् मुखे संस्कृतं भवति, सम्भाषणं भवति। अनन्तरं परीक्षा तु बिजुबिजुबि भवति, जुबि भवति, भीतिः न भवति। अरे प्रवेशपरीक्षा वा, इदानीं परिचयपरीक्षां लेखितुं समर्था अस्मि इति वदतु। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।